ॐ नमः शिवाय। श्री शिवसहस्रनामस्तोत्रम् अथ ध्यानम्। वन्दे शम्भुमुमापतिं सुरगुरुं, वन्दे जगत्कारणं, वन्दे पन्नगभूषणं मृगधरं, वन्दे पशूनां पतिं, वन्दे सूर्यशशाङ्कवह्निनयनं, वन्दे मुकुन्दप्रियं, वन्दे भक्तजनाश्रयश्च वरदं, वन्दे शिवं शङ्करं। श्रीवासुदेव उवाच। ततः स प्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिप्राह विप्रर्षिर्नाम सङ्ग्रहमादितः। उपमन्युरुवाच। ब्रह्मप्रोक्तैर्ऋषिप्रोक्तैर्वेदवेदाङ्गसम्भवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः। महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा दण्डिना भक्त्या कृतैर्वेदकृतात्मना। यथोक्तैः साधुभिख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभं। श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं ब्रह्म ब्रह्मप्रोक्तं सनातनं। वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वाहितो मम वरयैनं भवं देवं भक्तस्त्वं परमेश्वरं। तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनं। न शक्यं विस्तरात् कृष्णं वक्तुं सर्वस्य केनचित्। युक्तेनापि विभूतीनामपि वर्षशतैरपि यस्यादिमध्यमन्तश्च सुरैरपि न गम्यते। कस्तस्य शक्नुयात् वक्तुं गुणान् काष्ण्येन माधव। किन्तु देवस्य महता संक्षिप्तार्थपदाक्षरं। शक्तितश्चरितं वक्ष्ये प्रसादात्तस्य धीमतः। अप्राप्य तु ततोऽनुज्ञां न शक्यस्तोतुमीश्वरः। यदा तेनाभ्यनुज्ञातस्तुतो वै स तदा मया अनादिनिधनस्याहं जगद्योर्नेर्महात्मनः। नाम्नां किञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः। वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः। शृणु नाम्नां चयं कृष्ण यदुक्तं पद्मयोनिनः। दशनामसहस्राणि यान्याह प्रपितामहः। तानि निर्मथ्य मनसा दध्नो कृतमिवोद्धृतं। गिरे सारं यथा हेम पुष्पसारं यथा मधु। कृथासारं यथा मण्डस्तथैव सारमुद्धृतं। सर्वपापाहमिदं चतुर्वेदसमन्वितं। प्रयत्नेनाधिगन्तव्यं धार्यश्च प्रयतात्मना। माङ्गल्यं पौष्टिकैश्चैव रक्षोघ्नं पावनं महत्। इदं भक्ताय दातव्यं श्रद्धदानास्तिकाय च। नाश्रद्धधानरूपाय नास्तिकायाजितात्मने। यश्चाभ्यसूयते देवं कारणात्मानमीश्वरं स कृष्णनरकं याति सह पूर्वैः सहात्मजैः। इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम्। इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमम्। यज्ञात्वान्तकालेऽपि गच्छेद परमां गतिं। पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम्। इदं ब्रह्मा पुरा धृत्वा सर्वलोकपितामहः। सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत्। तदा प्रभृति चैवायामीश्वरस्य महात्मनः। तव राज इति ख्यातो जगत्यमरभूषितः। ब्रह्मलोकादयं स्वर्गे तव राजोऽवतारितः। यतस्तण्डीपुरा प्राप्ते न तण्डीकृतोऽभवत्। स्वर्गाच्चैवात्र भूर्लोकं तण्डिनाख्यवतारितः। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवं। ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परं। तेजसामपि यत्तेज तपसामपि यत्तपः। शान्तानामपि यः शान्तो द्वितीनामपि यो। द्युतिः। दान्तानामपि यो दान्तो धीमतामपि या च धीः। देवानामपि यो देवा ऋषीणामपि यस्तृषि। यज्ञानामपि यो यज्ञ शिवानामपि यः शिवः। रुद्राणामपि यो रुद्र प्रभा प्रभवतामपि। योगिनामपि यो योगी कारणानाश्च कारणं। यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः। अष्टोत्तरसहस्रं तु नाम्नां सर्वस्य मे शृणु। यश्रुत्वा मनुजव्याघ्र सर्वान् कामानवाप्स्यसि। ॐ नमः शिवाय। ॐ स्थिरस्थाणुप्रभुर्भीम प्रवरो वरदो वरः। सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः। जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः। हरश्च हरिणाक्षश्च सर्वभूतहरप्रभुः। प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः। श्मशानवासी भगवान् खजरो गोचरोर्दना। अभिवाद्यो महाकर्मा तपस्वी भूतभावनः। उन्मत्तवेषप्रच्छन्ना सर्वलोकप्रजापतिः। महारूपो महाकायो वृषरूपो महायशाः। महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः। लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दभिः। पवित्रश्च महांश्चैव नियमो नियमाश्रितः। सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः। सहस्राक्षो विशालाक्ष सोमो नक्षत्रसाधकः। चन्द्रसूर्यशनिकेतुर्ग्रहो ग्रहपतिर्वरः। अत्रिरत्र्या नमस्कर्ता मृगबाणार्पणो नखः। महातपा घोरतपा अदीनो दीनसाधकः। संवत्सरकरो मन्त्र प्रमाणं परमं तपः। योगी योज्यो महाबीजो महारेता महाबलः। सुवर्णरेता सर्वज्ञ सुबीजो बीजवाहनः। दशबाहुस्तनमिषो नीलकण्ठ उमापतिः। विश्वरूपस्वयं श्रेष्ठो बलवीरो बलो गणः। गणकर्ता गणपतिर्दिग्वासा काम एव च। मन्त्रवित्परमो मन्त्र सर्वभावकरो हरः। कमण्डलुधरो धन्वी बाणहस्तः कपालवान्। अशनीशदघ्नी खड्गी पट्टिशी चायुधी महान्। स्रुवहस्तस्वरूपश्च तेजस्तेजस्करो निधिः। उषिणीषि च सुवक्त्रश्च उदग्रो विदनस्तथा। दीर्घश्च हरिकेशश्च सुदीर्घकृष्ण एव च। शृगालरूपसिद्धार्थो मुण्डः सर्वशुभङ्करः। अजश्च बहुरूपश्च गन्धधारीकपर्द्यपि। ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः। त्रिजडी चीरवासाश्च रुद्रसेनापतिर्विभुः। अहश्चरो नक्तञ्जरस्तिग्ममन्युः सुवर्चसः। गजः दैत्यः कालो लोकधाता गुणाकरः। सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः। कालयोगी महानाद सर्वकामश्चतुष्पथः। निशाचरप्रेतचारी भूतचारी महेश्वरः। बहुभूतो बहुधर स्वर्भानुनमितो गतिः। नित्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः। घोरो महातपापाशो नित्यो गिरिरुहो नभः। सहस्रहस्तो विजयो व्यवसायो ह्यतन्त्रितः। अधर्षणो धर्षणात्मा यज्ञः कामनाशकः। दक्षयागापहारी च सुसहो मध्यमस्तथा। तेजोपहारी बलः मुदितोऽर्थोजितो वरः। गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः। न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः। सुतीक्ष्णदशनश्चैव महाकायो महाननः। विश्वक्सेनो हरिर्यज्ञ संयुगापीडवाहनः। तीक्ष्णतापश्च हर्यश्व सहायः कर्मकालवित्। विष्णुप्रसादितो यज्ञ समुद्रो बडवामुखः हुताशनसहायश्च प्रशान्तात्मा हुताशनः। उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धि सर्वविग्रह एव च। शिखी मुण्डी जडी ज्वाली मूर्तिजो मूर्धगो बली वेणवी पणवी ताली खली कालकडङ्कटः। नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः। विमोचनः सुसरणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च महीचारी श्रुतस्तथा। सर्वतुर्यनिनादी च सर्वतोऽभ्यपरिग्रहः व्यालरूपो गृहावासी गुहो माली तरङ्गवित्। त्रिदशस्त्रिकालदृक् कर्म सर्वबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः। साङ्ख्यप्रसादो दुर्वासा सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित्। सर्ववासः सर्वचारी दुर्वासा वासवो मरः हैमो हेमकरो यज्ञ सर्वधारी धरोत्तमः। लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः सङ्ग्रहो निग्रहः कर्ता सर्पचीरनिवासनः। मुख्यो मुख्यश्च देहश्च काहली सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपधृत्। सर्वकामवरश्चैव सर्वतः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति ह्यवशखगः। रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगा महावेगो मनोवेगो निशाचरः। सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मनिरालोक सम्भग्नश्च सहस्रदः। पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यश्वत्थोऽर्थकरो यशः। वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः। भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्ठिभागो गवाम्पतिः। वज्रहस्तश्च विष्कम्भी चमुस्तम्भेन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः। वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित्। ईशान ईश्वरः कालो निशाचारी पिनागवान् निमित्तस्थो निमित्तश्च नन्दिर्नन्दिकरो हरिः। नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः। चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षस्तुराध्यक्षो योगाध्यक्षो युगावहः। बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहाससङ्कल्पश्च गौतमोऽथ निशाकरः। दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरः कलि लोककर्ता पशुपति महाकर्ता ह्यनौषधः। अक्षरं परमं ब्रह्म बलवच्चक्र एव च नीतिर्ह्यनीति शुद्धात्मा शुद्धो मान्यो गतागतः। बहुप्रसादसुस्वप्नो दर्पणो धत्तमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः। महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो ह्युतिधूम्रो हुतो हविः। वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रहः। स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः। कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशाः। महामूर्धा महामात्रो महानेत्रो निशालयः। महान्तको महाकर्णो महोष्ठश्च महाहनुः। महानासो महाकम्बु महाग्रीवश्मशानभाक् महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः। लम्बनो लम्बितोष्ठश्च महामायपयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः। महानखो महारोमो महाकेशो महाजडः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः। स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः। गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षसामास्य ऋक्सहस्रामिदेक्षणः। यजुपादभुजो गुह्य प्रकाशो जङ्गमस्तथा अमोघार्थप्रसादश्च अभिगम्यः सुदर्शनः। उपकारप्रियः सर्वकनककाञ्चनच्छविः नाभिर्नन्दिकरो भावपुष्करस्थपतिः स्थिरः। द्वादशस्त्रासनाश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरकालपूजितः। सगणो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः। लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लसम्पन्ना शुचिर्भूतनिषेवितः। आश्रमस्थक्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखताम्राष्ठो ह्यम्बुजालस्तु निश्चलः। कपिलः कपिशः आयुश्चैव परोपरा गन्धर्व्यो ह्यदितिर्दाक्ष्य सुविज्ञेयः सुशारदः। परश्रुधायुधो देवो ह्यनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः। उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः। बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञारी स कामारिर्महादंष्ट्रो महायुधः। बहुधा निन्दितः सर्व शङ्करः शङ्करोधनः अमरेशो महादेवो विश्वदेवः सुरारिः। अहिर्बुध्न्यो निलाभश्च चेकितानोहविस्तथा अजैकपाच कापाली त्रिशङ्कुरजितः शिवः। धन्वन्तरिर्धूमकेतु स्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः। प्रभावः सर्वगो वायुरर्यमा सवितारविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः। विभुर्वर्णविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भ चन्द्रवक्त्रो नीलो नलः। बलवांशोपशान्तश्च पुराणपुण्यचञ्जुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः। सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवसुखासक्ता सदसत्सर्वरत्नवित्। कैलासगिरिवासी च हिमवद्गिरिसंशयः कुलहारी कुलकर्ता बहुविद्यो बहुप्रदः। वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्चदः सारग्रीवो महाजत्रुरलोलश्च महौषधः। सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः सिंहनादसिंहदंष्ट्र सिंहगः सिंहवाहनः। प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारङ्गो नवचक्राङ्ग केतुमाली सुभावनः। भूतालयो भूतपतिरहोरात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः। अमोघः संयतो ह्यश्यो भोजनप्राणधारणः धृतिमान् मतिमान् दक्ष सत्कृतश्च युगाधिपः। गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहापालप्रवेशिनाम्। प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपस्तक्तो रतिर्नरः। महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुश्चरश्चलः। आवेदनीय आदेश सर्वगन्धसुखावहः। तोरणस्तारणो वात परिधिः पथिकेश्वरः। संयोगो वर्धनो वृद्धो हृदि वृद्धो गुणाधिकः। नित्य आत्मसहायश्च देवासुरपतिपतिः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्णवः। आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः। वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः। शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः। अक्षश्च रथयोगी च सर्वयोगी महाबलः। समाम्नायो समाम्नाय तीर्थदेवो महारथः। निर्जीवो जीवनो मन्त्र शुभाक्षो बहुकर्कशः। रत्नप्रभूतो रत्नाङ्गो महार्णवनिपातविद्। मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः। आरोहणोऽधिरोहश्च शीलधारी महायशाः। सेनाकल्पो महाकल्पो योगो युगकरो हरिः। युगरूपो महारूपो महानागहनो वधः। न्यायनिर्वपणपाद पण्डितो ह्यचलोपमः। बहुमालो महामाला शशिहरसुलोचनः। विस्तारो लवणकूपस्त्रियुगः सफलोदयः। त्रिलोचनो विषण्णाङ्गो मणिविद्धो जडाधरः। बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सहः। निवेदनः सुखाजातः सुगन्धारो महाधनुः। गन्धपाली च भगवानुत्थानः सर्वकर्मणां। मन्धानो बहुलो वायु सकलः सर्वलोचनः। तलस्थालकरस्थाली ऊर्ध्वसंहननो महान्। छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयक्रमः। मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः। हर्यक्षककुभो वज्री शतजिह्वः सहस्रपात्। सहस्रमूर्धा देवेन्द्र सर्ववेदमयो गुरुः। सहस्रबाहुः सर्वाङ्ग शरण्यं सर्वलोककृत्। पवित्रं तृककुन्मन्त्र कनिष्ठकृष्णपिङ्गलः। ब्रह्मदण्डविनिर्माता शतघ्नी पाशशक्तिमान्। पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः। गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद् ब्राह्मणो गतिः। अनन्तरूपो नैकात्मा तिग्मतेजा स्वयम्भुवः। ऊर्ध्वगात्मा पशुपति पातरंहा मनोजवः। चन्दने पद्मनालाग्रसुरभ्युत्तरणो नरः। कर्णिकारमहास्रग्वी नीलमौली पिनाकधृत्। उमापतिरुमाकान्तो जाह्नवीधृतुमाधवः। वरो वराहो वरदो वरेण्यः सुमहास्वनः। महाप्रसादो दमनः शत्रुहा श्वेतपिङ्गलः। पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत्। सर्वपाशमुखस्यक्षो धर्मसाधारणो वरः। चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः। साध्यर्षिर्वसुरादित्यो विवस्वान् सवितो मृतः। व्यासः सर्गः सुसंक्षेपो विस्तरपर्ययो नरः। ऋतुः संवत्सरो मास पक्षसङ्ख्यासमापनः। कलाकाष्ठालवा मात्रा मुहूर्ताः क्षपाक्षणाः। विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः। सदसद्व्यक्तमव्यक्तं पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टवं। निर्वाणं ह्लादनश्चैव ब्रह्मलोकपराङ्गतिः। देवासुरविनिर्माता देवासुरपरायणः। देवासुरगुरुर्देवो देवासुरनमस्कृतः। देवासुरमहामात्रो देवासुरगणाश्रय। देवासुरगणाध्यक्षो देवासुरगणाग्रणी। देवादिदेवो देवर्षिर्देवासुरवरप्रदः। देवासुरेश्वरो विश्वो देवासुरमहेश्वरः। सर्ववेदमयो चिन्त्यो देवतात्मात्मसम्भवः। उद्भिस्त्रिविक्रमो वैद्यो विरजो नीरजो मरः। ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभ। विबुधोऽग्रवरः सूक्ष्म सर्ववेदस्तपोमयः। सुयुक्तशोभनो वज्री प्रासानां प्रभवो व्ययः। गुहः कान्तो निजः सर्ग पवित्रं सर्वपावनः। शृङ्गी शृङ्गप्रियो बभ्रुराजराजो निरामयः। अभिरामः सुरगणो विरामः सर्वसाधनः। ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः। स्थावराणां पदिश्चैव नियमेन्द्रियवर्धनः। सिद्धार्थः सिद्धभूतार्थो अचिन्त्यः सत्यव्रतः शुचिः। व्रताधिपः परं ब्रह्म भक्तानां परमागतिः। विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्। इति नाम्नां अष्टाधिकं शतकं समाप्तम्। यथा प्रधानं भगवानिति भक्त्या स्तुतो मया। यन्न ब्रह्मादयो देवा विदुस्तत्त्वेन नश्ययः। स्तोतव्यमर्च्यं वन्द्यश्च कस्तोष्यति जगत्पतिं। भक्त्या त्वेवं पुरस्कृत्य मया यज्ञपतिर्विभुः। ततोऽभ्यनुज्ञां सम्प्राप्य स्तुतो मतिमतां वरः। शिवमेभिस्तुवन् देवं नामभिः पुष्टिवर्धनैः। नित्ययुक्तः शुचिर्भक्तः प्राप्नोत्यात्मानमात्मना। एतद्धि परमं ब्रह्म परं ब्रह्माधिगच्छति। ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्परं। स्तूयमानो महादेव तुष्यते नियतात्मभिः। भक्तानुकम्पी भगवान् आत्मसंस्थाकरो विभुः। तथैव च मनुष्येषु ये मनुष्या प्रधानतः। आस्तिका श्रद्धधानाश्च बहुभिर्जन्मभिस्तवै। भक्त्या ह्यनन्यमीशानां परं देवं सनातनं। कर्मणा मनसा वाचा भावेनामिततेजसः। शयाना जाग्रमाणाश्च व्रजन्युपविशंस्तथा। उन्मिषन्निमिषंश्चैव चिन्तयन्तः पुनः पुनः। शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवम्। स्तुवन्तः स्तूयमानाश्च तुष्यन्ति च रमन्ति च। जन्मकोटिसहस्रेषु नानासंसारयोनिषु। जन्तोर्विगतपापस्य भवे भक्तिप्रजायते। उत्पन्ना च भवे भक्तिरनन्या सर्वभावतः। भाविनः कारणे चास्य सर्वयुक्तस्य सर्वथा। एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते। निर्विघ्ना निश्चला रुद्रे भक्तिरव्यभिचारिणी। तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणां। येन यान्ति परां सिद्धिं तद्भागवतचेतसः। ये सर्वभावानुगता प्रपद्यन्ते महेश्वरं। प्रपन्नवत्सरो देव संसारार्तान् समुद्धरेत्। एवमन्ये विकुर्वन्ति देवा संसारमोचनं। मनुष्याणामृते देवं नान्या शक्तिस्तपोबलम्। इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः। कृत्तिवासास्तुतः कृष्ण तण्डिना शुभबुद्धिना। स्तवमेतं भगवतो ब्रह्मा स्वयमधारयत्। गीयते च सबुध्येत ब्रह्मा शङ्करसन्निधौ। इदं पुण्यं पवित्रश्च सर्वदा पापनाशनं। योगदं मोक्षदश्चैव स्वर्गदं तोषदं तथा। एवमेतत् पठन्ते या एकभक्त्या तु शङ्करं। या गतिः साङ्ख्ययोगानां व्रजन्त्येतां गतिं तथा। स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ। हर्दमेकं चरेद्भक्त प्राप्नेयादीप्सितं फलम्। एतत् रहस्यं परमं ब्रह्मणो हृदि संस्थितं। ब्रह्मा प्रोवाच शक्राय शक्रप्रोवाच मृत्यवे। मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तण्डिमागमत्। महता तपसा प्राप्तस्तण्डिना ब्रह्मसत्मनि। तण्डिप्रोवाच शुक्राय गौतमाय च भार्गवः। वैवस्वताय मनवे गौतमप्राह माधव। नारायणाय साध्याय समाधिष्ठाय धीमते। यमाय प्राह भगवान् साध्यो नारायणोच्युत। नाचिकेताय भगवानाह वैवस्वतो यमः। मार्कण्डेयाय वार्ष्णेय नाचिकेतोऽभ्यभाषत। मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दन। तवाप्यहममित्रघ्नस्तवं दद्यां ह्यविश्रुतं स्वर्गमारोग्यमायुष्यं धन्यं वेदेन संमितं नास्य विघ्नं विकुर्वन्ति दानवायक्षराक्षसाः पिशाचायादुत्थाना वा गुह्यका भुजगा अपि। यः पठेदशुचिः पार्थ ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्षन्तु सो अश्वमेधफलं लभेत्। इति श्रीमहाभारते अनुशासनपर्वणि महादेवसहस्रनामस्तोत्रे सप्तदशोऽध्यायः। श्रीपरमेश्वराय नमः। ॐ तत्सत्। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय।